ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಚೈತ್ರ ಮಾಸದ ಶುಕ್ಲ ಪ್ರದೋಷದ ಈ ದಿನ ನಾವು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಹಾಗೂ ಶಿವದೇವರಿಗೆ ಪ್ರಿಯವಾದ ಮಂತ್ರವೊಂದನ್ನು ಕೇಳೋಣ ಶಿವದೇವರಿಗೆ ಬರೀ ಒಂದೇ ಒಂದು ಬಿಲ್ವ ಪತ್ರೆಯನ್ನು ಅರ್ಪಿಸಿ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ವಿಶ್ವಾಸ ಹಾಗೂ ಶ್ರದ್ಧೆಯಿಂದ ಕೇಳಿದರೆ ಕೋಟಿ ಯಜ್ಞ ಮಾಡಿದ ಫಲ ಸಿಗುತ್ತದೆ ಮಹಾದೇವ ದೇವರ ಆಶೀರ್ವಾದ ದೊರೆಯುತ್ತದೆ ಮಾಡಿದ ತಪ್ಪುಗಳಿಂದ ಉತ್ಪತ್ತಿಯಾದ ಪಾಪಕರ್ಮಗಳು ಪರಿಹಾರವಾಗುತ್ತವೆ ಮತ್ತು ಜೀವನ ಅಮೃತದ ಸಮಾನವಾಗುತ್ತದೆ

ಒಂದು ವೇಳೆ ಕರ್ಮದಲ್ಲಿ ನಾನು ಜಾಗೃತನಾಗಿ ವರ್ತಿಸದಿದ್ದರೆ ಪ್ರಾರ್ಥನೆ ಜನರು ಎಲ್ಲ ರೀತಿಯಿಂದ ನಾನು ವರ್ತಿಸಿದಂತೆಯೇ ವರ್ತಿಸಬಹುದು ಎಂದು ಮಂತ್ರ ಜಪಿಸುವ ಮೊದಲು ನನ್ನದೊಂದು ವಿನಂತಿ ಭಕ್ತರೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಓಂ ನಮ ಶಿವಾಯ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च ैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् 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 भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् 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 भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भववृक्षस्य वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भववृक्षस्य वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भववृक्षस्य वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैक बिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भववृक्षस्य वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भववृक्षस्य वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् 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 भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भववृक्षस्य वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भववृक्षस्य वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव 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 वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् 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 भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् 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 भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च ैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् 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 भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् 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 भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् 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 भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भववृक्षस्य वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भववृक्षस्य वृक्षस्य महादेव प्रियस्य च एकैक बिल्बपत्रेण कोटियज्ञ भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञ फलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च एकैकबिल्वपत्रेण कोटियज्ञफलम् भवेत् अमृतोद्भव वृक्षस्य महादेव प्रियस्य च